त्रिचत्वारिंशः सर्गः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः। वनं भग्नं मया चैत्यप्रासादो न विनाशितः। तस्मात् प्रासादमप्येवम् इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलम्। चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह कपिश्रेष्ठो हनुमान् मारुतात्मजः। आरुह्य गिरिसङ्काशं प्रासादं हरियूथपः। बभौ स सुमहातेजाः प्रतिसूर्य इवोदितः। सम्प्रधृष्य च दुर्धर्षं चैत्यप्रासादमुत्तमम् हनुमान् प्रज्वलन् लक्ष्म्या पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः। धृष्टमास्फोटयामास लङ्कान् शब्देन पूरयन्। तस्या स्फोटितशब्देन महता श्रोत्रघातिना पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः। अस्त्रविज्जयतान् रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतान् सर्वरक्षसाम्। एवमुक्त्वा विमानस्थश्चैत्यस्थान् हरियूथपः। ननाद भीमनिर्ह्रादो रक्षसान् जनयन् भयम्। तेन शब्देन महता चैत्यपालाः ययुः। गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वधान्। विसृजन्तो महाकाया मारुतिं पर्यवारयन्। ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः। आजघ्नुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः। आवर्त इव गङ्गायास्तो यस्य विपुलो महान्। परिक्षिप्य हरिश्रेष्ठं स बभौ रक्षसाङ्गणः। ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः। प्रासादस्य महन्तस्य स्तम्भं हेमपरिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः। ततस्तं भ्रामयामास शतधारं महाबलः। तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यत। दह्यमानं ततो दृष्ट्वा प्रासादं हरियूथपः। स राक्षसशतं हत्वा वज्रेणीन्द्र इवासुरान्। अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत्। मादृशानां सहस्राणि विसृष्टानि महात्मनां। बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम्। अटन्ति वसुधां कृत्स्नां वयमन्ये च वानराः। दशनागबलाः केचिद्दशगुणोत्तराः। केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः।
सन्ति चौघबलाः केचिद्वायुबलोपमाः अप्रमेयबलाश्चान्ये तत्रासन्हर्यूथपाः ईदृग्विधैस्तु हरिभिर्वृतो दन्तनखायुधैः शतैः शतसहस्रैश्च कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरीलङ्का न यूयन्न च रावणः यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मना। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 43 सर्गः। 44 सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामधनुर्धरः रक्तमाल्याम्बरधरस्रग्वीरुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुःशक्रधनुः प्रख्यं महद्रुचिरसायकं विस्फारयाणो वेगेन वज्राशनिसमस्वनं तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रथेन खरयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तन्तोरणविटङ्कस्थं हनुमन्तं महाकपिं जम्बुमाली महाबाहुर्विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैर्दशभिस्तं कपीश्वरम् तस्य चक्षुषुभे ताम्रं शरेणाभिहतं मुखं शरदीवाम्बुजं फुल्लं विद्धं भास्कररश्मिना तत्तस्य रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां तरसा तां समुत्पाट्य चिक्षेपबलवद्बली तां शरैर्दशभिः क्रुद्धस्ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेपसुबहून् बाणान् जम्बुमाली महाबलः सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तु स्तनान्तरे सशरैः पूरिततनुः क्रोधेन महतावृतः तमेव परिघङ्गृह्य भ्रामयामास वेगितः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिघं पातयामास जम्बुमालेर्महोरसि तस्य चैव शिरो नास्ति न बाहू न च जानुनी न धनुर्न रथो नाश्वास्तत्रा दृश्यन्तनीषवः सह तस्तरसा तेन जम्बुमाली महाबलः पपातनिहतो भूमौ चूर्णिताङ्गविभूषणः
जम्बुमालिञ्च निहतं किङ्करांश्च महाबलान् चुक्रोधरावणः श्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रो निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशाशु निशाचरेश्वरः। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 44 सर्गः। 45 सर्गः। ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुताः निर्ययुर्भवनात्तस्मात् सप्तार्चिवर्चसः महाबलपरीवारा धनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदां श्रेष्ठाः परस्परजयैषिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिः पताकिभिः तोयदस्वननिर्घोषैर्वाजियुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टास्तटित्वन्त इवाम्बुदाः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ते परस्परसङ्घर्षात् तप्तकाञ्चनभूषणाः अभिपेतुर्हनूमन्तं तोरणस्थमवस्थितम् सृजन्तो बाणवृष्टिं ते रथगर्जितनिस्वनाः वृष्टिमन्त इवाम्भोदा विचेरुर्नैरृताम्बुदाः अवकीर्णस्ततस्ताभिर्हनुमान् शरवृष्टिभिः अभवत्संवृताकारः शैलराडिव वृष्टिभिः सशरान् मोघयामास तेषामाशुचरः कपिः रथवेगं च वीराणां विचरन् विमलेऽम्बरे सतैः क्रीडन् धनुष्मद्भिर्व्योम्नि वीरः प्रकाशते धनुष्मद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे सकृत्वानिनदङ्घोरं त्रासयन्स्तां महाचमूं चकार हनुमान् वेगं तेषु रक्षस्सु वीर्यवान् तलेनाभ्यहनत् कांश्चित् पादैः कांश्चित् परन्तपः मुष्टिनाभ्यहनन् कांश्चिन्नखैः कांश्चिद्व्यदारयत् प्रममाथोरसा कांश्चिदूरुभ्यामपरान् कपिः केचित्तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत्सर्वं दिशो दशभयार्दितम् विनेदुर्विस्वरन्नागा निपेतुर्भुवि वाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णाभवद्रथैः स्रवतारुधिरेणाथ स्रवन्त्यो दर्शिताः पथि विविधैश्च स्वरैर्लङ्का ननादविकृतं तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैस्तमेव वीरोऽभिजगामतोरणम्। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 45 सर्गः। 46 सर्गः।
हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारश्चकारमतिमुत्तमम् सविरूपाक्षयूपाक्षौ दुर्धरञ्चैव राक्षसम् प्रघसंभासकर्णञ्च पञ्चसेनाग्रनायकान् सन्दिदेशदशग्रीवो वीरान्नयविशारदान् हनुमद्ग्रहणे व्यग्रान् वायुवेगसमान् युधे यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गाः सकपिश्शास्यतामिति यत्नैश्च खलु भाव्यं स्यात् तमसाद्यवनालयम् कर्म चापि समाधेयं देशकालाविरोधिनम् न ह्यहन्तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वथा तन्महद्भूतं महाबलपरिग्रहम् भवेदिन्द्रेण वा सृष्टमस्मदर्थं तपोबलात् सनागयक्षगन्धर्वा देवासुरमहर्षयः युष्माभिः सहितैः सर्वैर्मया सह विनिर्जिताः तैरवश्यं विधातव्यं व्यलीकं किञ्चिदेव नः तदेव नात्र सन्देहः प्रसह्य परिगृह्यताम् नावमान्यो भवद्भिश्च हरिर्धीरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वाली च सह सुग्रीवो जाम्बवांश्च महाबलः नीलसेनापतिश्चैव ये चान्ये द्विविदादयः नैव तेषां गतिर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहो न रूपपरिकल्पनम् महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्थाय क्रियतामस्य निग्रहः कामन् लोकास्त्रयस्येन्द्राः ससुरासुरमानवाः भवतामग्रतस्थातुं न पर्याप्ता रणाजिरे तथापि तु न यज्ञेन जयमाकाङ्क्षता रणे आत्मारक्ष्यः प्रयत्नेन युद्धसिद्धिर्हि चञ्चला ते स्वामि वचनं सर्वे प्रतिगृह्य महौजसः समुत्पेतुर्महावेगा हुताशसमतेजसः रथैर्मत्तैश्च मातङ्गैर्वाजिभिश्च महाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैर्सर्वैश्चोपचिताबलैः ततस्तन्ददृशुर्वीरा दीप्यमानं महाकपिं रश्मिमन्तमिवोद्यन्तं स्वतेजोरश्मिमालिनं तोरणस्थं महासत्त्वं महावेगं महाबलम् महामतिं महोत्साहं महाकायं महाभुजं तं समीक्ष्यैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्तैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः तस्य पञ्चायसास्तीक्ष्णाः शिताः पीतमुखाः शराः शिरस्युत्पलपत्राभा दुर्धरेण निपातिताः सतैः पञ्चभिराविद्धशरैः शिरसि वानरः उत्पपातनदन्व्योम्नि दिशो दश विनादयन्
ततस्तु दुर्धरो वीरः सरथः सज्यकार्मुकः किरंशरशतैस्तीक्ष्णैरभिपेदे महाबलः स कपिर्वारयामास तं व्योम्निशरवर्षिणं वृष्टिमन्तं पयोदान्ते पयोदमिव मारुतः अर्ध्यमानस्ततस्तेन दुर्धरेणानिलात्मजः चकारकदनं भूयो व्यवर्धत च वेगवान् सदूरं सहसोत्पत्य धुर्धरस्य रथे हरिः निपपात महावेगो विद्युद्राशिर्गिरारिव ततः समथिताष्टाश्वं रथं भग्नाक्षकूबरं विहायन्यपतद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्धर्षा उत्पेतुः अरिन्दमौ सताभ्यां सहसोत्पत्य विष्ठितो विमलेऽम्बरे मुद्गराभ्यां महाबाहुर्वक्षस्यभिहतः कपिः तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य तमुत्पाट्य च वानरः तावुभौ राक्षसौ वीरौ जघानपवनात्मजः ततस्तान् स्त्रीन् हतान् ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः प्रसह्य प्रघसो हरिम् भासकर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलं यशस्विनमवस्थितं पट्टिशेन शिताग्रेण प्रघसः प्रत्ययोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमं सताभ्यां विक्षतैर्गात्रैरसृग्दिग्धतनूरुहः अभवद्वानरः क्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरेशृङ्गं समृगव्यालपादपं जघान हनुमान् वीरो राक्षसौ कपिकुञ्जरः ततस्तेष्ववसन्नेषु सेनापतिषु पञ्चसु बलं तदवशेषञ्च नाशयामास वानरः अश्वैरश्वान् गजैर्नागान् योधैर्योधान् रथैर्रथान् स कपिर्नाशयामास सहस्राक्ष इवासुरान् हतैर्नागैश्च तुरगैर्भग्नाक्षैश्च महारथैः हतैश्च राक्षसैर्भूमि रुद्धमार्गासमन्ततः ततः कपिस्तान् ध्वजिनीपतीन् रणे निहत्य वीरान् सबलान् सवाहनान् तदेव वीरः परिगृह्य तोरणं कृतक्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 46 सर्गः। 47 सर्गः। सेनापतीन् पञ्चशतु प्रमापितान् हनुमतासानुचरान् सवाहनान् समीक्ष्य राजा समरोद्धतोन्मुखं कुमारमक्षं प्रसमैक्षताग्रतः स तस्य दृष्ट्यर्पणसम्प्रचोदितः प्रतापवान् काञ्चनचित्रकार्मुकः समुत्पपाताथ सदस्युदीरितो
द्विजातिमुख्यैर्हविषेव पावकः। ततो महद्बालदिवाकरप्रभं प्रतप्तजाम्बूनदजालसन्ततं रथं समास्थाय ययौ सवीर्यवान् महाहरिन्तं प्रति नैरृतर्षभः। ततस्तपःसङ्ग्रहसञ्चयार्जितं प्रतप्तजाम्बूनदजालशोभितं पताकिनं रत्नविभूषितध्वजं मनोजवाष्टाश्ववरैः सुयोजितं सुरासुराधृष्यमसङ्गचारिणं रविप्रभं व्योमचरन् समाहितं सतूर्णमष्टासिनिबद्धबन्धुरं यथाक्रमावेशितशक्तितोमरं विराजमानं प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा। दिवाकराभं रथमास्थितस्ततः स निर्जगामामरतुल्यविक्रमः सपूरयन् खञ्चमहीं च साचलां तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सहितो रणस्थितं समर्थमासीनमुपागमत्कपिं सतं समासाद्य हरिं हरीक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितं विस्मितजातसम्भ्रमः समैक्षताक्षो बहुमानचक्षुषा स तस्य वेगं च कपेर्महात्मनः पराक्रमं चारुषु पार्थिवात्मजः विचारयन् स्वं च बलं महाबलो हिमक्षये सूर्य इवाभिवर्धते। सजातमन्युः प्रसमीक्ष्य विक्रमं स्थिरं स्थिरः संयति दुर्निवारणं समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शरैस्त्रिभिश्रितैः। ततः कपिं तं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोर्जितम् अवैक्षताक्षः समुदीर्णमानसः सबाणपाणिः प्रगृहीतकार्मुकः सहेमनिष्काङ्गदचारुकुण्डलः समाससादाशु पराक्रमः कपिं तयोर्बभूवाप्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः ररास भूमिर्न ततापभानुमान् ववौ न वायुः प्रचचाल चाचलः कपेः कुमारस्य च वीक्ष्य संयुगं ननादचद्यौ रुदधिश्च चुक्षुभे ततः स वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविषानिवोरगान् समाधिसंयोगविमोक्षतत्त्वविच्छरानथत्रीन् कपिमूर्ध्न्यपातयत् सतैः शरैर्मूर्ध्नि समन्निपातितैः क्षरन्नसृग्दिग्धविवृत्तलोचनः नवोदितादित्यनिभः शरांशुमान् व्यराजतादित्य इवांशुमालिकः ततः स पिङ्गाधिपमन्त्रिसत्तमः समीक्ष्य तं राजवरात्मजं रणे उदग्रचित्रायुधचित्रकार्मुकं जहर्षचापूर्यतचाहवोन्मुखः समन्दराग्रस्थ इवांशुमालिको विवृद्धकोपो बलवीर्यसंयुतः कुमारमक्षं सबलं सवाहनं ददाह नेत्राग्निमरीचिभिस्तदा ततः स बाणासनचित्रकार्मुकः शरप्रवर्षो युधिराक्षसाम्बुदः शरान्मुमोचाशु हरीश्वराचले वलाहको वृष्टिमिवाचलोत्तमे ततः कपिस्तं रणचण्डविक्रमं विवृद्धतेजो बलवीर्यसंयुतं कुमारमक्षं प्रसमीक्ष्य संयुगे
ननादहर्षाद्घनतुल्यविक्रमम् सबालभावाद्युधिवीर्यदर्पितः प्रवृद्धमन्युः क्षतजोपमेक्षणः समाससादाप्रतिमं कपिं रणे गजो महाकूपमिवावृतं तृणैः सतेन बाणैः प्रसभन्निपातितैश्चकारनादं घननादनिस्वनः समुत्पपाताशु नभः समारुतिर्भुजोरुविक्षेपणघोरदर्शनः समुत्पतन्तं समभिद्रवद्बली सराक्षसानां प्रवरः प्रतापवान् रथिश्रेष्ठतमः किरणशरैः पयोधरः शैलमिवाश्मवृष्टिभिः सतान् शरांस्तस्य विमोक्षयन् कपिश्चचार वीरः पथि वायुसेविते शरान्तरे मारुतवद्विनिष्पतन्मनोजवः संयतिचण्डविक्रमः तमात्तबाणासनमाहवोन्मुखं खमास्तृणन्तं विशिखैः शरोत्तमैः अवैक्षताक्षं बहुमानचक्षुषा जगामचिन्ताञ्च समारुतात्मजः ततः शरैर्भिन्नभुजान्तरः कपिः कुमारवीरेण महात्मना नदन् महाभुजः कर्मविशेषतत्त्वविद्विचिन्तयामास रणे पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययं कर्म महन्महाबलः न चास्य सर्वाहवकर्मशोभिनः प्रमापणी मे मतिरत्र जायते अयं महात्मा च महाश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयं कर्मगुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साहविवृद्धमानसः समीक्षते मां प्रमुखाग्रतस्थितः पराक्रमो ह्यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रगामिनः न खल्वयन्नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापणन्त्वेव ममाद्य रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगन्तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकार वेगन्तु महाबलस्तदा मतिं च चक्रेस्य वधे महाकपिः सतस्य तानष्टहयान् महाजवान् समाहितान् भारसहान् विवर्तने जघानवीरः पथि वायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः सतस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीडः परिमुक्तकूबरः पपात भूमौ हतवाजिरम्बरात् सतं परित्यज्य महारथो रथं सकार्मुकः खड्गधरः खमुत्पतन् तपोभियोगादृशिरुग्रवीर्यवान् विहाय देहं मरुतामिवालयम् ततः कपिस्तं विचरन्तमम्बरे पतत्रिराजानिलसिद्धसेविते समेत्य तं मारुततुल्यविक्रमः क्रमेण जग्राह सपादयोर्दृढम् सतं समाविध्य सहस्रशः कपिर्महोरगङ्गृह्य इवाण्डजेश्वरः मुमोच वेगात् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः सभग्नबाहुरुकटिशिरोधरः क्षरन्नसृङ्निर्मथितास्थिलोचनः प्रभिन्नसन्धिः प्रविकीर्णबन्धनो
हतः क्षितौ वायुसुतेन राक्षसः महाकपिर्भूमितले निपीड्यतं चकार रक्षोऽधिपतेर्महद्भयम् महर्षिभिश्चक्रचरैर्महाव्रतैः समेत्य भूतैश्च स यक्षपन्नगैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैर्हते कुमारे स कपिर्निरीक्षितः निहत्य तं वज्रिसुतोपमं रणे कुमारमक्षं क्षतजोपमेक्षणं तमेव वीरोऽभिजगामतोरणं कृतक्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 47 सर्गः। 48 सर्गः। ततस्तु रक्षोऽधिपतिर्महात्मा हनूमताक्षे निहते कुमारे मनः समाधाय सदेवकल्पं समादिदेशेन्द्रजितं सरोषः त्वमस्त्रविच्छस्त्रविदां वरिष्ठः सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु च दृष्टकर्मा पितामहाराधनसञ्चितास्त्रः तवास्त्रबलमासाद्य नासुरानमरुद्गणाः न शेकुः समरे स्थातुं सुरेश्वरसमाश्रिताः न कश्चित्त्रिषु लोकेषु संयुगेन गतश्रमः भुजवीर्याभिगुप्तश्च तपसा चाभिरक्षितः देशकालविभागज्ञस्त्वमेव मतिसत्तमः न तेऽस्त्यशक्यं समरेषु कर्मणा न तेऽस्त्यकार्यं मतिपूर्वमन्त्रणे न सोऽस्ति कश्चित्त्रिषु सङ्ग्रहेषु वै न वेद यस्तेऽस्त्रबलं बलं च ते ममानुरूपं तपसो बलं च ते पराक्रमश्चास्त्रबलं च संयुगे न त्वां समासाद्य रणावमर्दे मनश्रमं गच्छति निश्चितार्थं निहताः किङ्कराः सर्वे जम्बुमाली च राक्षसः अमात्यपुत्रा वीराश्च पञ्चसेनाग्रयायिनः बलानि सुसमृद्धानि साश्वनागरथानि च सहोदरस्ते दयितः कुमारोक्षश्च सूदितः न हि तेष्वेव मे सारो यस्त्वय्यरिनिषूदन इदं हि दृष्ट्वा मतिमन्महद्बलं कपेः प्रभावं च पराक्रमं च त्वमात्मनश्चापि समीक्ष्य सारं कुरुष्व वेगं स्वबलानुरूपं बलावमर्धस्त्वयि सन्निकृष्टे यथा गतेषां यतिशान्तशस्त्रौ तथा समीक्ष्यात्मबलं परं च समारभस्वास्त्रविदां वरिष्ठ न वीरसेनागणशोच्यवन्ति न वज्रमादाय विशालसारं न मारुतस्यास्य गतेः प्रमाणं न चाग्निकल्पः करणेन हन्तुं तमेवमर्थं प्रसमीक्ष्य सम्यक् स्वकर्मसाम्याद्धिसमाहितात्मा स्मरंश्च दिव्यं धनुषोऽस्त्रवीर्यं व्रजाक्षतं कर्म समारभस्व न खल्वियं मतिश्रेष्ठा यत्त्वां सम्प्रेषयाम्यहम् इयं च राजधर्माणां क्षत्रियस्य मतिर्मता नानाशस्त्रेषु सङ्ग्रामे वैशारद्यमरिन्दम
अवश्यमेवं बोद्धव्यं काम्यश्च विजयो रणे। ततः पितुस्तद्वचनं निशम्य प्रदक्षिणं दक्षसुतप्रभावः। चकार भर्तारमदीनसत्त्वो रणाय वीरः प्रतिपन्नबुद्धिः। ततस्तैः स्वगणैरिष्टैरिन्द्रजित्प्रतिपूजितः युद्धोद्धतः कृतोत्साहः सङ्ग्रामं प्रत्यपद्यत। श्रीमान् पद्मपलाशाक्षो राक्षसाधिपतेः सुतः निर्जगाममहातेजाः समुद्र इव पर्वसु। सपक्षिराजोपमतुल्यवेगैर्व्यालैश्चतुर्भिः सिततीक्ष्णदंष्ट्रैः रथं समायुक्तमसह्यवेगं समारुरोहेन्द्रजिदिन्द्रकल्पः। सरथी धन्विनां श्रेष्ठः शस्त्रज्ञोऽस्त्रविदां वरः। रथेनाभिययौ क्षिप्रं हनुमान् यत्र सोऽभवत्। स तस्य रथनिर्घोषं ज्यास्वनङ्कार्मुकस्य च निशम्य हरिवीरोऽसौ सम्प्रहृष्टतरोऽभवत्। सुमहच्चापमादाय शितशल्यांश्च सायकान् हनुमन्तमभिप्रेत्य जगामरणपण्डितः। तस्मिंस्ततः संयतिजातहर्षे रणाय निर्गच्छति चापबाणौ। दिशश्च सर्वाः कलुषा बभूवुर्मृगाश्च रौद्रा बहुधा विनेदुः। समागतास्तत्र तु नागयक्षा महर्षयश्चक्रचराश्च सिद्धाः। नभः समावृत्य च पक्षिसङ्घा विनेदुरुच्चैः परमप्रहृष्टाः। आयान्तं सरथं दृष्ट्वा तूर्णमिन्द्रजितं कपिः विननादमहानादं व्यवर्धत च वेगवान्। इन्द्रजित्तु रथं दिव्यमास्थितश्चित्रकार्मुकः धनुर्विस्फारयामास तटिदूर्जितनिस्वनम्। ततः समेतावति तीक्ष्णवेगौ महाबलौ तौ रणनिर्विशङ्कौ। कपिश्च रक्षोऽधिपतेश्च पुत्रः सुरासुरेन्द्राविव बद्धवैरौ। स तस्य वीरस्य महारथस्य धनुष्मतः संयतिसम्मतस्य। शरप्रवेगं व्यहनत्प्रवृद्धश्चचारमार्गे पितुरप्रमेयः। ततः शरानायततीक्ष्णशल्यान् सुपत्रिणः काञ्चनचित्रपुङ्खान्। मुमोच वीरः परवीरहन्ता सुसन्नतान् वज्रनिपातवेगान्। स तस्य तत्स्यन्दननिस्वनं च मृदङ्गभेरीपटहस्वनं च विकृष्यमाणस्य च कार्मुकस्य निशम्य घोषं पुनरुत्पपात। शराणामन्तरेष्वाशु व्यवर्तत महाकपिः हरिस्तस्याभिलक्ष्यस्य मोघयन् लक्ष्यसङ्ग्रहम्। शराणामग्रतस्तस्य पुनः समभिवर्तत। प्रसार्य हस्तौ हनुमानुत्पपातानिलात्मजः। तावुभौ वेगसम्पन्नौ रणकर्मविशारदौ। सर्वभूतमनुग्राही चक्रतुर्युद्धमुत्तमम्। हनुमतो वेदनराक्षसोऽन्तरं न मारुतिस्तस्य महात्मनोऽन्तरम्। परस्परं निर्विषहौ बभूवतुः
समेत्य तौ देवसमानविक्रमौ ततस्तु लक्ष्ये स विहन्यमाने शरेष्वमोघेषु च सम्पतत्सु जगामचिन्तां महतीं महात्मा समाधिसंयोगसमाहितात्मा ततो मतिं राक्षसराजसूनुश्चकार तस्मिन् हरिवीरमुख्ये अवध्यतान्तस्य कपेः समीक्ष्य कथन्निगच्छेदिति निग्रहार्थम् ततः पैतामहं वीरः सोऽस्त्रमस्त्रविदां वरः सन्दधेषु महातेजाः तं हरिप्रवरं प्रति अवध्योऽयमिति ज्ञात्वा तमस्त्रेणास्त्रतत्त्ववित् निजग्राह महाबाहुर्मारुतात्मजमिन्द्रजित् तेन बद्धस्ततोऽस्त्रेण राक्षसेन स वानरः अभवन्निर्विचेष्टश्च पपात च महीतले ततोऽथ बुद्ध्वा स तदस्त्रबन्धं प्रभोः प्रभावाद्विगतात्मवेगः पितामहानुग्रहमात्मनश्च विचिन्तयामास हरिप्रवीरः ततः स्वायम्भुवैर्मन्त्रैर्ब्रह्मास्त्रमभिमन्त्रितं हनुमांश्चिन्तयामास वरदानं पितामहात् न मेऽस्त्रबन्धस्य च शक्तिरस्ति विमोक्षणे लोकगुरोः प्रभावात् इत्येव मत्वा विहितोऽस्त्रबन्धो मयात्मयोनेरनुवर्तितव्यः सवीर्यमस्त्रस्य कपिर्विचार्य पितामहानुग्रहमात्मनश्च विमोक्षशक्तिं परिचिन्तयित्वा पितामहाज्ञामनुवर्तते स्म अस्त्रेणापि हि बद्धस्य भयं मम न जायते पितामहमहेन्द्राभ्यां रक्षितस्यानिलेन च ग्रहणे वापि रक्षोभिर्महान् मे गुणदर्शनः राक्षसेन्द्रेण संवादस्तस्माद् गृह्णन्तु मां परे स निश्चितार्थः परवीरहन्ता समीक्ष्यकारी विनिवृत्तचेष्टः परैः प्रसह्याभिगतैर्निगृह्य ननादतैस्तैः परिभर्त्स्यमानः ततस्तं राक्षसा दृष्ट्वा निर्विचेष्टमरिन्दमं बबन्धुषणवल्कैश्च द्रुमचीरैश्च संहतैः सरोचयामास परैश्च बन्धनं प्रसह्य वीरैरभिनिग्रहं च कौतूहलान् मां यदि राक्षसेन्द्रो द्रष्टुं व्यवस्येदिति निश्चितार्थः सबद्धस्तेन वल्केन विमुक्तोऽस्त्रेण वीर्यवान् अस्त्रबन्धः स चान्यं हि न बन्धमनुवर्तते अथेन्द्रजित्तु द्रुमचीरबद्धं विचार्य वीरः कपिसत्तमन्तं विमुक्तमस्त्रेण जगामचिन्तां नान्येन बद्धो ह्यनुवर्ततेऽस्त्रम् अहो महत्कर्म कृतं निरर्थकं न राक्षसैर्मन्त्रगतिर्विमृष्टा पुनश्च मन्त्रे विहतेऽस्त्रमन्यत् प्रवर्तते संशयिता स्म सर्वे अस्त्रेण हनुमान् मुक्तो नात्मानमवबुध्यत कृष्यमाणस्तु रक्षोभिस्तैश्च बन्धैर्निपीडितः हन्यमानस्ततः क्रूरैर्राक्षसैः काष्ठमुष्टिभिः
समीपं राक्षसेन्द्रस्य प्राकृष्यत स वानरः। अथेन्द्रजित्तं प्रसमीक्ष्य मुक्तमस्त्रेण बद्धं द्रुमचीरसूत्रैः न्यदर्शयत्तत्र महाबलन्तं हरिप्रवीरं सगणाय राज्ञे। तं मत्तमिव मातङ्गं बद्धं कपिवरोत्तमं राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन्। कोऽयं कस्य कुतो वात्र किं कार्यं को व्यपाश्रयः इति राक्षसवीराणां तत्र सञ्जज्ञिरे कथाः। हन्यतां दह्यतां वापि भक्ष्यतामिति चापरे राक्षसास्तत्र संक्रुद्धाः परस्परमथाब्रुवन्। अतीत्य मार्गं सहसा महात्मा स तत्र रक्षोऽधिपपादमूले ददर्श राज्ञः परिचारवृद्धान् गृहं महारत्नविभूषितं च। स ददर्श महातेजा रावणः कपिसत्तमं रक्षोभिर्विकृताकारैः कृष्यमाणमितस्ततः। राक्षसाधिपतिं चापि ददर्श कपिसत्तमः तेजोबलसमायुक्तं तपन्तमिव भास्करम्। सरोषसंवर्तितताम्रदृष्टिर्दशाननस्तं कपिमन्ववेक्ष्य अथोपविष्टान् कुलशीलवृद्धान् समादिशत्तं प्रतिमन्त्रिमुख्यान्। यथाक्रमन्तैः स कपिर्विपृष्टः कार्यार्थमर्धः स च मूलमादौ निवेदयामास हरीश्वरस्य दूतः सकाशादहमागतोऽस्मि। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 48 सर्गः। 49 सर्गः। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतां राक्षो रक्षोऽधिपमवैक्षत। भ्राजमानं महार्हेण काञ्चनेन विराजता मुक्ताजालावृतेनाथ मकुटेन महाद्युतिं वज्रसंयोगसंयुक्तैर्महार्हमणिविग्रहैः हेमैराभरणैश्चित्रैर्मनसेव प्रकल्पितैः महार्हक्षौमसंवीतं रक्तचन्दनरूषितं स्वनुलिप्तं विचित्राभिर्विविधाभिश्च भक्तिभिः विपुलैर्दर्शनीयैश्च रक्ताक्षैर्भीमदर्शनैः दीप्ततीक्ष्णमहादंष्ट्रैः प्रलम्बदशनच्छदैः शिरोभिर्दशभिर्वीरं भ्राजमानं महौजसं नानाव्यालसमाकीर्णैः शिखरैरिव मन्दरम् नीलाञ्जनचयप्रख्यं हारेणूरसिराजता पूर्णचन्द्राभवक्त्रेण सबलाकमिवाम्बुदम् बाहुभिर्बद्धकेयूरैश्चन्दनोत्तमरूषितैः भ्राजमानाङ्गदैः पीनैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगसंस्कृते उत्तमास्तरणास्तीर्णे सूपविष्टं वरासने अलङ्कृताभिरत्यर्थं प्रमदाभिः समन्ततः
वालव्यजनहस्ताभिरारात् समुपसेवितं दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैर्निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिश्चतुर्भिर्बलदर्पितैः कृत्स्नं परिवृतं लोकं चतुर्भिरिव सागरैः मन्त्रिभिर्मन्त्रतत्त्वज्ञैरन्यैश्च शुभबुद्धिभिः अन्वास्यमानं सचिवैः सुरैरिव सुरेश्वरम् अपश्यद्राक्षसपतिं हनुमानतितेजसं विष्ठितं मेरुशिखरे सतोऽयमिवतो यदम् सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयं परमं गत्वा रक्षोधिपमवैक्षत भ्राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यमहो सत्त्वमहोद्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तता यद्यधर्मो न बलवान् स्यादयन् राक्षसेश्वरः स्यादयन् सुरलोकस्य सशक्रस्यापि रक्षिता अस्य क्रूरैर्नृशंसैश्च कर्मभिर्लोककुत्सितैः सर्वे बिभ्यति खल्वस्माल्लोकाः सामरदानवाः अयं ह्युत्सहिते क्रुद्धः कर्तुमीकार्णवं जगत् इति चिन्तां बहुविधामकरोन्मतिमान् हरिः दृष्ट्वा राक्षसराजस्य प्रभावममितौजसः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 49 सर्गः। 50 सर्गः। तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षं पुरतस्थितं रोषेण महताविष्टो रावणो लोकरावणः शङ्काहतात्मा दध्यौ स कपीन्द्रं तेजसावृतम् किमेष भगवान् नन्दी भवेत् साक्षादिहागतः येन शप्तोऽस्मि कैलासे मया सञ्चालिते पुरा सोऽयं वानरमूर्तिः स्यात् किंस्विद्बाणो महासुरः स राजा रोषतां राक्षः प्रहस्तं मन्त्रिसत्तमम् कालयुक्तमुवाचेदं वचो विपुलमर्थवत् दुरात्मा पृच्छ्यतामेष कुतः किं वास्य कारणं वनभङ्गे च कोऽस्यार्थो राक्षसीनां च तर्जने मत्पुरीमप्रधृष्यां वा गमने किं प्रयोजनम् आयोधने वा किं कार्यं पृच्छ्यतामेष दुर्मतिः रावणस्य वचः श्रुत्वा प्रहस्तो वाक्यमब्रवीत् समाश्वसि हि भद्रन्ते नभिः कार्यात् त्वया कपे यदि तावत्तमिन्द्रेण प्रेषितो रावणालयं तत्त्वमाख्याहि मा भूत्ते भयं वानरमोक्ष्यसे यदि वैश्रवणस्य त्वं यमस्य वरुणस्य वा चाररूपमिदं कृत्वा प्रविष्टो नः पुरीमिमाम् विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरं तेजो रूपमात्रं तु वानरं
तत्त्वतः कथयस्वाद्य ततो वानरमोक्ष्यसे। अनृतं वदतश्चापि दुर्लभं तव जीवितम्, अथवा यन्निमित्तस्ते प्रवेशो रावणालये। एवमुक्तो हरिवरस्तदा रक्षो गणेश्वरम्, अब्रवीन्नास्मि शक्रस्य यमस्य वरुणस्य वा। धनदेन न मे सख्यं विष्णुना नास्मि चोदितः, जातिरेव मम त्वेषा वानरोऽहमिहागतः। दर्शने राक्षसेन्द्रस्य दुर्लभे तदिदं मया, वनं राक्षसराजस्य दर्शनार्थे विनाशितम्। ततस्ते राक्षसाः प्राप्ता बलिनो युद्धकाङ्क्षिणः, रक्षणार्थं तु देहस्य प्रतियुद्धामया रणे। अस्त्रपाशैर्न शक्योऽहं बद्धुं देवासुरैरपि, पितामहादेववरो मामाप्येषोऽभ्युपागतः। राजानं द्रष्टुकामेन मयास्त्रमनुवर्तितं, विमुक्तो ह्यहमस्त्रेण राक्षसैस्त्वभिपीडितः। केनचिद्राजकार्येण सम्प्राप्तोऽस्मि तवान्तिकम्, दूतोऽहमिति विज्ञेयो राघवस्यामि तौजसः। श्रूयतां चापि वचनं मम पथ्यमिदं प्रभो। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 50 सर्गः। 51 सर्गः। तन्समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः, वाक्यमर्थवदव्यग्रस्तमुवाच दशाननम्। अहं सुग्रीवसन्देशादिह प्राप्तस्तवालयम्, राक्षसेन्द्रहरीशत्वां भ्राता कुशलमब्रवीत्। भ्रातुशृणु समादेशं सुग्रीवस्य महात्मनः, धर्मार्थोपहितं वाक्यमिह चामुत्र चक्षमम्। राजा दशरथो नाम रथकुञ्जरवाजिमान्, पितेव बन्धुर्लोकस्य सुरेश्वरसमद्युतिः। ज्येष्ठस्तस्य महाबाहुः पुत्रः प्रियकरः प्रभुः, पितुर्निर्देशान्निष्क्रान्तः प्रविष्टो दण्डकावनम्। लक्ष्मणेन सह भ्रात्रा सीतया चापि भार्यया, रामो नाम महातेजा धर्म्यं पन्थानमाश्रितः। तस्य भार्या वने नष्टा सीतापतिमनुव्रता, वैदेहस्य सुता राज्ञो जनकस्य महात्मनः। समार्गमाणस्तां देवीं राजपुत्रः सहानुजः, ऋष्यमूकमनुप्राप्तः सुग्रीवेण समागतः। तस्य तेन प्रतिज्ञातं सीतायाः परिमार्गणं, सुग्रीवस्यापि रामेण हरिराज्यं निवेदितं। ततस्तेन मृधे हत्वा राजपुत्रेण वालिनं, सुग्रीवस्थापितो राज्ये हरिऋक्षाणां गणेश्वरः। त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः, रामेण निहतः संख्ये शरेणैकेन वानरः। स सीतामार्गणे व्यग्रः सुग्रीवः सत्यसङ्गरः, हरीन् सम्प्रेषयामास दिशः सर्वा हरीश्वरः। तां हरीणां सहस्राणि शतानि नियुतानि च,
दिक्षु सर्वासु मार्गन्ते ह्यधश्चोपरि चाम्बरे वैनतेयसमाः केचित् तत्रानिलोपमाः असङ्गतयशशीघ्रा हरिवीरा महाबलाः अहन्तु हनुमान्नाम मारुतस्यौरसः सुतः सीतायास्तु कृते तूर्णं शतयोजनमायतं समुद्रं लङ्घयित्वैव तान् दिदृक्षुरिहागतः भ्रमता च मया दृष्टा गृहे ते जनकात्मजा तद्भवान् दृष्टधर्मार्थस्तपः कृतपरिग्रहः परदारान् महाप्राज्ञ नोपरोद्धुं त्वमर्हसि न हि धर्मविरुद्धेषु बह्वपायेषु कर्मसु मूलघातिषु सज्जन्ते बुद्धिमन्तो भवद्विधाः कश्च लक्ष्मणमुक्तानां रामकोपानुवर्तिनां शराणामग्रतस्थातुं शक्तो देवासुरेष्वपि न चापितृषु लोकेषु राजन् विद्येत कश्चन राघवस्य व्यलीकं यः कृत्वा सुखमवाप्नुयात् तत्त्रिकालहितं वाक्यं धर्म्यमर्थानुबन्धि च मन्यस्व नरदेवाय जानकी प्रतिदीयताम् दृष्टा हीयं मया देवी लब्धं यदिह दुर्लभम् उत्तरं कर्म यच्छेषं निमित्तं तत्र राघवः लक्षितेयं मया सीता तथा शोकपरायणा गृह्ययान्नाभिजानासि पञ्चास्यामिव पन्नगीं नेयं जरयितुं शक्या सासुरैरमरैरपि विषसंसृष्टमत्यर्थं भुक्तमन्नमिवौजसा तपःसन्तापलब्धस्ते योऽयं धर्मपरिग्रहः न स नाशयितुन्याय्य आत्मप्राणपरिग्रहः अवध्यतां तपोभिर्यां भवान् समनुपश्यति आत्मनः सासुरैर्देवैर्हेतुस्तत्राप्ययं महान् सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानवो न गन्धर्वो न यक्षो न च पन्नगः तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि न तु धर्मोपसंहारमधर्मफलसंहितं तदेव फलमन्वेति धर्मश्चाधर्मनाशनः प्राप्तं धर्मफलं तावद्भवता नात्र संशयः फलमस्याप्यधर्मस्य क्षिप्रमेव प्रपत्स्यसि जनस्थानवधं बुद्ध्वा वालिवधं तथा रामसुग्रीवसंख्यं च बुद्ध्यस्वहितमात्मनः कामं खल्वहमप्येकः सवाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तस्तस्यैष तु न निश्चयः रामेण हि प्रतिज्ञातं हरिऋक्षगणसन्निधौ उत्सादनममित्राणां सीतायैस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यः किं पुनस्त्वद्विधो जनः यान्सीतेत्यभिजानासि येयं तिष्ठति ते वशे कालरात्रीति तां विद्धि सर्वलङ्काविनाशिनीं तदलङ्कालपाशेन सीता विग्रहरूपिणा स्वयं स्कन्धावसक्तेन क्षेममात्मनि चिन्त्यताम् सीतायास्तेजसा दग्धां रामकोपप्रपीडितां दह्यमानामिमां पश्य पुरीं साट्टप्रतोलिकाम्
स्वानि मित्राणि मन्त्रींश्च ज्ञातीन् भ्रातॄन् सुतान् हितान् भोगान् दारांश्च लङ्काञ्च मा विनाशमुपानय सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य सभूतान् सचराचरान् पुनरेव तथा स्रष्टुं शक्तो रामो महायशः देवासुरनरेन्द्रेषु यक्षरक्षो गणेषु च विद्याधरेषु सर्वेषु गन्धर्वेषु रगेषु च सिद्धेषु किन्नरेन्द्रेषु पतत्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वकालेषु नास्ति सः यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमम् सर्वलोकेश्वरस्यैवं कृत्वा विप्रियमुत्तमं रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवाश्च दैत्याश्च निशाचरेन्द्र गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ताः समरेषु सर्वे ब्रह्मा स्वयंभूश्चतुराननो वा रुद्रस्त्रिनेत्रस्त्रिपुरान्तको वा इन्द्रो महेन्द्रस्सुरनायको वा त्रातुं न शक्ता युधिरामवध्यम् ससौष्ठवोपेतमदीनवादिनः कपेर्निशम्या प्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशत्तस्य वधं महाकपेः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 51 सर्गः 52 सर्गः तस्य तद्वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयत्तस्य वधं रावणः क्रोधमूर्छितः वधे तस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यं नानुमेने विभीषणः तं रक्षोऽधिपतिं क्रुद्धं तच्च कार्यमुपस्थितं विदित्वा चिन्तयामास कार्यं कार्यविधौ स्थितः निश्चितार्थस्ततः साम्ना पूज्यं शत्रुजिदग्रजम् उवाच हितमत्यर्थं वाक्यं वाक्यविशारदः क्षमस्व रोषं त्यज राक्षसेन्द्र प्रसीद मद्वाक्यमिदं शृणुष्व वधं न कुर्वन्ति परावरज्ञा दूतस्य सन्तो वसुधाधिपेन्द्राः राजधर्मविरुद्धं च लोकवृत्तेश्च गर्हितं तव चासदृशं वीर कपेरस्य प्रमापणं धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः परावरज्ञो भूतानां त्वमेव परमार्थवित् गृह्यन्ते यदि रोषेण त्वादृशोऽपि विपश्चितः ततः शास्त्रविपश्चित्त्वं श्रम एव हि केवलम् तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्र दुरासद युक्तायुक्तं विनिश्चित्य दूतदण्डो विधीयताम् विभीषणवचः श्रुत्वा रावणो राक्षसेश्वरः रोषेण महताविष्टो वाक्यमुत्तरमब्रवीत् न पापानां वधे पापं विद्यते शत्रुसूदन तस्मादेनं वधिष्यामि वानरं पापचारिणं
अधर्ममूलं बहुदोषयुक्तमनार्यजुष्टं वचनं निशम्य उवाच वाक्यं परमार्थतत्त्वं विभीषणो बुद्धिमतां वरिष्ठः। प्रसीद लङ्केश्वर राक्षसेन्द्र धर्मार्थयुक्तं वचनं शृणुष्व। दूतानवध्यान् समयेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः। असंशयं शत्रुरयं प्रवृद्धः कृतं ह्यनेना प्रियमप्रमेयं। न दूतवध्यां प्रवदन्ति सन्तो दूतस्य दृष्टा बहवो हि दण्डाः। वैरूप्यमङ्गेषु कशाभिघातो मौढ्यं तथा लक्षणसन्निपातः। एतान् हि दूते प्रवदन्ति दण्डान् वधस्तु दूतस्य ननः श्रुतोऽपि। कथञ्च धर्मार्थविनीतबुद्धिः परावरप्रत्ययनिश्चितार्थः। भवद्विधः कोपवशे हि तिष्ठेत् कोपन्नियच्छन्ति हि सत्त्ववन्तः। न धर्मवादे न च लोकवृत्ते न शास्त्रबुद्धिग्रहणेषु चापि। विद्येत कश्चित्तव वीरतुल्यस्त्वह्युत्तमः सर्वसुरासुराणां। शूरेण वीरेण निशाचरेन्द्र सुरासुराणामपि दुर्जयेन। त्वया प्रगल्भाः सुरदैत्यसङ्घा जिताश्च युद्धेष्वसकृन्नरेन्द्राः। न चाप्यस्य कपेर्घाते कञ्चित् पश्याम्यहं गुणं। तेष्वयं पात्यतां दण्डो यैरयं प्रेषितः कपिः। साधुर्वा यदि वा साधुः परैरेष समर्पितः। ब्रुवन् परार्थं परवान्न दूतो वधमर्हति। अपि चास्मिन् हते राजन्नान्यं पश्यामि खेचरम्। इह यः पुनरागच्छेत् परं पारं महोदधेः। तस्मान्नास्य वधे यत्नः कार्यः परपुरञ्जय। भवान् सेन्द्रेषु देवेषु यत्नमास्थातुमर्हति। अस्मिन् विनष्टे न हि दूतमन्यं पश्यामि यस्तौ नरराजपुत्रौ। युद्धाय युद्धप्रियदुर्विनीता उद्योजयेद्दीर्घपथावरुद्धौ। पराक्रमोत्साहमनिस्वनाञ्च सुरासुराणामपि दुर्जयेन। त्वया मनोनन्दननैरृतानां युद्धाय तिर्नाशयतुं न युक्ता। हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु। मनस्विनः शस्त्रभृतां वरिष्ठाः कोट्यग्रतस्ते सुभृताश्च योधाः। तदेकदेशेन बलस्य तावत् केचित्तवादेशकृतोऽभियान्तु। तौ राजपुत्रौ विनिगृह्य मूढौ परेषु ते भावयितुं प्रभावम्। निशाचराणामधिपो नुजस्य विभीषणस्योत्तमवाक्यमिष्टम्। जग्राह बुद्ध्या सुरलोकशत्रुर्महाबलो राक्षसराजमुख्यः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 52 सर्गः। 53 सर्गः। तस्य तद्वचनं श्रुत्वा दशग्रीवो महात्मनः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। सम्यगुक्तं हि भवता दूतवध्या विगर्हिता। अवश्यन्तु वधादन्यः क्रियतामस्य निग्रहः। कपीनां किल लाङ्गूलमिष्टं भवति भूषणं
तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यन्त्विमन्दीनमङ्गवैरूप्यकर्षितं समित्रज्ञातयः सर्वे बान्धवाससुहृज्जनाः। आज्ञापयद्राक्षसेन्द्रः पुरं सर्वं सचत्वरं लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्कशाः वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकैः पटैः। संवेष्ट्यमाने लाङ्गूले व्यवर्धतमहाकपिः शुष्कमिन्धनमासाद्य वनेष्विव हुताशनः। तैलेन परिषिच्याथ तेऽग्निं तत्रावपातयन् लाङ्गूलेन प्रदीप्तेन राक्षसांस्तानपातयत्। रोषामर्षपरीतात्मा बालसूर्यसमाननः लाङ्गूलं सम्प्रदीप्तं द्रष्टुं तस्य हनूमतः सहस्रीबालवृद्धाश्च जग्मुः प्रीता निशाचराः। स भूयः सङ्गतैः क्रूरैर्राक्षसैर्हरिसत्तमः निबद्धः कृतवान् वीरस्तत्कालसदृशीं मतिं। कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः छित्त्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः। यदि भर्तुहितार्थाय चरन्तं भर्तृशासनात् बध्नन्त्येते दुरात्मानो न तु मे निष्कृतिः कृता। सर्वेषामेव पर्याप्तो राक्षसानामहं युधे किन्तु रामस्य प्रीत्यर्थं विषहिष्येऽहमीदृशम्। लङ्का चारयितव्या वै पुनरेव भवेदिति। रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानतः अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये। कामं बद्धस्य मे भूयः पुच्छस्योद्दीपनेन च पीडां कुर्वन्तु रक्षांसि न मेऽस्ति मनसः श्रमः। ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं परिगृह्य ययुर्हृष्टा राक्षसाः कपिकुञ्जरम्। शङ्खभेरीनिनादैस्तं घोषयन्तः स्वकर्मभिः राक्षसाः क्रूरकर्माणश्चारयन्ति स्म तां पुरीम्। अन्वीयमानो रक्षोभिर्ययौ सुखमरिन्दमः हनुमांश्चारयामास राक्षसानां महापुरीम्। अथापश्यद्विमानानि विचित्राणि महाकपिः संवृतान् भूमिभागांश्च सुविभक्तांश्च चत्वरान्। वीथीश्च गृहसम्बाधाः कपिशृङ्गाटकानि च तथा रथ्योपरथ्याश्च तथैव गृहकान्तरान्। गृहांश्च मेघसङ्काशान् ददर्श पवनात्मजः। चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चारीक इति राक्षसाः। स्त्रीबालवृद्धाः निर्जग्मुस्तत्र तत्र कुतूहलात् तं प्रदीपितलाङ्गूलं हनुमन्तं दिदृक्षवः। दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनूमतः राक्षस्यस्ताविरूपाक्ष्यः शंसुर्देव्यास्तदप्रियम्। यस्त्वया कृतसंवादः सीते ताम्रमुखः कपिः
लाङ्गूलेन प्रदीप्तेन स एष परिणीयते। श्रुत्वा तद्वचनं क्रूरमात्मापहरणोपमं वैदेही शोकसन्तप्ता हुताशनमुपागमत्। मङ्गलाभिमुखी तस्य सा तदासीन्महाकपेः। उपतस्थे विशालाक्षी प्रयता हव्यवाहनम्। यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितन्तपः, यदि चास्त्येकपत्नीत्वं शीतो भव हनूमतः। यदि किञ्चिदनुक्रोशस्तस्य मय्यस्ति धीमतः, यदि वा भाग्यशेषो मे शीतो भव हनूमतः। यदि मां वृत्तसम्पन्नां तत्समागमलालसां स विजानाति धर्मात्मा शीतो भव हनूमतः। यदि मां तारयेदार्यः सुग्रीवः सत्यसङ्गरः, अस्माद्दुःखाम्बुसंरोधाच्छीतो भव हनूमतः। ततस्तीक्ष्णार्चिरव्यग्रः प्रदक्षिणशिखो नलः, जज्वालमृगशावाक्ष्याः शंसन्निव शिवं कपेः। हनुमज्जनकश्चापि पुच्छानलयुतो निलः, ववौ स्वास्थ्यकरो देव्याः प्रालेयानिलशीतलः। दह्यमाने च लाङ्गूले चिन्तयामास वानरः, प्रदीप्तोऽग्निरयङ्कस्मान्न मां दहति सर्वतः। दृश्यते च महाज्वालः न करोति च मे रुजं, शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठितः। अथवा तदिदं व्यक्तं यद्दृष्टं प्लवता मया, रामप्रभावादाश्चर्यं पर्वतः सरितां पतौ। यदि तावत् समुद्रस्य मैनाकस्य च धीमतः, रामार्थं सम्भ्रमस्तादृक् किमग्निर्न करिष्यति। सीतायाश्चान्दृशंस्येन तेजसा राघवस्य च, पितुश्च मम सख्येन न मां दहति पावकः। भूयः स चिन्तयामास मुहूर्तं कपिकुञ्जरः, उत्पपाताथ वेगेन ननाद च महाकपिः। पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतं, विभक्तरक्षः सम्बाधमाससादानिलात्मजः। स भूत्वा शैलसङ्काशः क्षणेन पुनरात्मवान्, ह्रस्वतां परमां प्राप्तो बन्धनान्यवशातयत्। विमुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निभः, वीक्षमाणश्च ददृशे परिघन्तो रणश्रियम्। सतं गृह्य महाबाहुः कालायसपरिष्कृतं, रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः। सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां, प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य इवार्चिमाली। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 53 सर्गः। 54 सर्गः। वीक्षमाणस्ततो लङ्कां कपिः कृतमनोरथः, वर्धमानसमुत्साहः कार्यशेषमचिन्तयत्। किन्नु खल्ववशिष्टं मे कर्तव्यमिह साम्प्रतम्, यदेषां रक्षसां भूयः
सन्तापजननं भवेत्। वनं तावत् प्रमथितं प्रकृष्टा राक्षसा हताः। बलैकदेशः क्षपितः शेषं दुर्गविनाशनम्। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम्। अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः। यो ह्यहं ममलाङ्गूले दीप्यते हव्यवाहनः। अस्य सन्तर्पणं न्याय्यं कर्तुमेभिर्गृहोत्तमैः। ततः प्रदीप्तलाङ्गूलः सविद्युदिवतो यदः। भवनाग्रेषु लङ्काया विचचारमहाकपिः। गृहाद् गृहन् राक्षसानामुद्यानानि च वानरः। वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम्। अग्निं तत्र स निक्षिप्य श्वसनेन समो बली। ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान्। मुमोच हनुमानग्निं कालानलशिखोपमम्। वज्रदंष्ट्रस्य च तदा पुप्लुवे स महाकपिः। शुकस्य च महातेजाः सारणस्य च धीमतः। तथा चेन्द्रजितो वेश्म ददाह हरियूथपः। जम्बुमाले सुमालेश्च ददाह भवनं ततः। रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च। ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः। विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च। करालस्य पिशाचस्य शोणिताक्षस्य चैव हि। कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि। यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तथैव च। नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः। वर्जयित्वा महातेजा विभीषणगृहं प्रति। क्रममाणः क्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः। गृहेष्वृद्धिमतां वृद्धिं ददाह स महाकपिः। सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान्। आससादाथ लक्ष्मीवान् रावणस्य निवेशनम्। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते। मेरुमन्दरसङ्काशे सर्वमङ्गलशोभिते। प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितं। ननाद हनुमान् वीरो युगान्तजलदो यथा। श्वसनेन च संयोगादतिवेगो महाबलः। कालाग्निरिव जज्वाल प्रावर्धत हुताशनः। प्रदीप्तमग्निं पवनस्तेषु वेश्मस्वचारयत्। अभूच्छ्वसनसंयोगादतिवेगो हुताशनः। तानि काञ्चनजालानि मुक्तामणिमयानि च। भवनान्यवशीर्यन्त रत्नवन्ति महान्ति च। सञ्जज्ञेतुमुलशब्दो राक्षसानां प्रधावतां। स्वगृहस्य परित्राणे भग्नोत्साहोर्जितश्रियाम्। नूनमेषोऽग्निरायातः कपिरूपेण हा इति।
क्रन्दन्त्यः सहसापेतुः स्तनन्धयधरा स्त्रियः काश्चिदग्निपरीतेभ्यो हर्मेभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेभ्रेभ्यः सौदामन्य इवाम्बरात् वज्रविद्रुमवैडूर्यमुक्ता राजतसंहितान् विचित्रान् भवनाद्धातून् स्यन्दमानान् ददर्शसः नाग्निस्तृप्यति काष्ठानां तृणानां च यथा तथा हनूमान् राक्षसेन्द्राणां वधे किञ्चिन्न तृप्यते न हनूमद्विषस्तानां राक्षसानां वसुन्धरा क्वचित् किंशुकसङ्काशाः क्वचिच्छाल्मलिसन्निभाः क्वचित् कुङ्कुमसङ्काशाः शिखावह्नेश्च काशिरे हनूमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद्रुद्रेण त्रिपुरं यथा ततस्तु लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयं प्रदीप्तो हनूमता वेगवता विसृष्टः युगान्तकालानलतुल्यवेगः समारुतोऽग्निर्ववृधे दिविस्पृक् विधूमरश्मिर्भवनेषु सक्तो रक्षःशरीराज्यसमर्पितार्चिः आदित्यकोटिसदृशः सुतेजा लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशनिप्ररूढैर्भिन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो रूक्षप्रभः किंशुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाः प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो नीलो वा रुद्रोऽग्निरर्को धनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य इहागतो वानररूपधारी रक्षोपसंहारकरः प्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशाय परंसुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रतमागतं वा इत्येवमूचुर्बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्घान् सगृहान् सवृक्षान् दग्धां पुरीं तान् सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा सराक्षसासाश्वरथा सनागा सपक्षिसङ्घा समृगा सवृक्षा रुरोददीना तुमुलं सशब्दम् हा तात हा पुत्रककान्तमित्र हा जीवितं भोगयुतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दः कृतो घोरतरः सुभीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनूमतः क्रोधबलाभिभूता बभूव शापोपहतेव लङ्का ससम्भ्रमत्रस्तविषण्णराक्षसां समुज्ज्वलज्वालहुताशनाङ्कितां ददर्श लङ्कां हनुमान् महामनाः स्वयंभुकोपोपहतामिवावनिम् भङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं तां गृहरत्नमालिनीं
तस्थौ हनूमान् पवनात्मजः कपिः त्रिकूटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवांशुमाली स राक्षसांस्तान् बहूंश्च हत्वा वनञ्च भङ्क्त्वा बहुपादपन्तत् विसृज्य रक्षो भवनेषु चाग्निं जगाम रामं मनसा महात्मा ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवुर्देवगणाश्च सर्वे भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं रम्यां रराजस महाकपिः तत्र देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्रसुः देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरनागयक्षाः भूतानि सर्वाणि महान्ति तत्र जग्मुः परां प्रीतिमतुल्यरूपाम्। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 54 सर्गः।